नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप अर्जुन उवाच कार्पण्यदोषो महतः स्वभावः पृच्छामि त्वां तन्मूढचेताः यच्छ्रेयस्यां निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधि मां त्वां प्रपन्नं श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासूनगतासूंश्च नानुशोचन्ति पण्डिताः यदा ते कौमारण्यं तदा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यते यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं समृतत्वाय कल्पते वासांसि जीर्णानि यदा विहाय नवानि गृह्णाति नरोपराणि तदा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि नेहाभिक्रमनाशोऽस्ति प्रज्ञावायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोऽस्त्वकर्मणि థ్యాంక్ యూ అక్కడ వాళ్ళు నిలబడితే లైవ్ దానికి ఫోకస్ దానికి చేస్తుంది.